त्रिदलम् त्रिगुणाकारम् त्रिनेत्रम् च त्रियायुधम् त्रिजन्म पापसंहारम् एकबिल्वम् शिवार्पणम् त्रिशाखै बिल्वपत्रैश्च हच्छिद्रैः कोमलैः शुभैः तव पूजाम् करिष्यामि एकबिल्वम् शिवार्पणम् कोटिकन्या महादानम् तिलपर्वतकूटयः काञ्चनम् शैलदानेन एकबिल्वम् शिवार्पणम् काशीक्षेत्रनिवासम् च कालभैरवदर्शनम् प्रयागे माधवम् दृष्ट्वा एकबिल्वम् शिवार्पणम् इन्दुवारे व्रतम् स्थित्वा निराहारो महेश्वरा नक्तम् हौष्यामि देवेश एकबिल्वम् शिवार्पणम् रामलिङ्गप्रतिष्ठा च वैवाहिककृतम् तथा तटाकादि च सन्तानम्